अथ नवमोऽध्यायः ध्यानम्। बन्धूककाञ्चननिभम् रुचिराक्षमाला पाशाङ्कुशौ च वरदाम् निजबाहुदण्डैः बिभ्राणमिन्दुशकलाभरणम् त्रिनेत्रम् अर्धाम्बिकेशमनिशम् वपुराश्रयामि। ॐ राजोवाच, विचित्रमिदमाख्यातम् भगवन् भवता मम देव्याश्चरितमाहात्म्यम् रक्तबीजवधाश्रितम्। भोजश्चेच्छाम्यगम् श्रोतुम् रक्तबीज निपातिते चकारशुम्भो यत्कर्म निशुम्भश्चातिकोपनः। ऋषिरुवाच, चकारकोपमतुलम् रक्तबीजे निपातिते शुम्भासुरो निशुम्भश्च हतेष्वन्येषु चाहवे। हन्यमानम् महासैन्यम् विलोक्यामर्शमुद्वहन् अभ्यधावन्निशुम्भो च मुख्ययासुरसेनया तस्याग्रतस्तथा पृष्ठे पार्श्वयोश्च महासुराः। सन्दष्टौष्टपुडाः क्रुद्धा हन्तुम् देवीमुपाययुः। आजगाममगावीर्यः शुम्भो विश्वमलैर्वृतः। निगन्तुम् चण्डिकाम् कोपात् कृत्वा युद्धम् तु मातृभिः। ततो युद्धमदीवासीद्देव्या शुम्भनिशुम्भयोः। शरवर्षमतीवोऽग्रम् मेघयोरिव वर्षतोः। चिच्छेदांस्ताञ्छरांस्ताभ्याम् चण्डिका स्वशरोत्करैः ताडयामास चाङ्गेशो शस्त्रौघैरसुरेश्वरौ। निशुम्भ निशितम् खड्गम् चर्म चादाय सुप्रभम् अताडयन्मूर्ध्नि सिंहम् देव्या वागणमुत्तमम्। ताडिते वाहने देवे क्षुरप्रेणासिमुत्तमम्। निशुम्भस्याशु चिच्छेद चर्म चाप्यष्टचन्द्रकम्। छिन्ने चर्मणि खड्गे च शक्तिम् चिक्षेपसोऽसुरः। तामप्यस्य द्विधा चक्रे चक्रेणाभिमुखागता कोपाद्मातो निशुम्भोऽथ शूलम् जग्राहदानवः। आयातम् मुष्टिपातेन देवी तच्चाप्यचूर्णयत्। आविद्याथ गदाम् सोऽपि चिक्षेपचण्डिकाम् प्रति। सापि देव्या त्रिशूलेन भिन्ना भस्वत्वमागता। ततः परशुगस्तन्तमायान्तम् दैत्यपुङ्गवम् आहत्य देवी बाणौघैरपातयत भूतले। तस्मिन्निपतिते भूमौ निशुम्भे भीमविक्रमे। भ्रातर्यतेव संक्रुद्धः प्रययौ हन्तुमम्बिका। सरथस्थस्तथात्युच्चैर्गृहीत परमायुधैः भुजैरष्टाभिरतुलैर्व्याप्याशेषम् बभौ नवः। तमायान्तम् समालोक्य देवी शङ्खमवादयत्। ज्याशब्दम् चापि धनुषश्चकारातीव दुःसहम्। पूरयामास ककुभो निजगण्डास्वनेन च समस्तदैत्यसैन्यानाम् तेजो वदविधायिना। ततः सिंहो महानादैस्त्याजिदेभ महामदैः। पूरयामास गगनम् गाम् तथैव दिशो दश। ततः काली समुत्पत्य गगनम् क्ष्मामताडयत्। कराभ्याम् तन्निनादेन प्राक्स्वनास्ते तिरोहिताः। अट्टाट्टगासमशिवम् शिवदूते चकारः। तैः शब्दैरसुरास्त्रेषु शुम्भः कोपम् परम् ययौ। दुरात्मन्स्तिष्ठतिष्ठेति व्याजकाराम्बिका यदा
तदाजयेत्यभिगितं देवैराकाशसंस्थितैः शुम्भेनागत्य या शक्तिर्मुक्ता ज्वालातिभीषणा आयान्ति वह्निकूटाभासा निरस्ता महोल्कया सिंहनादेन शुम्भस्य व्याप्तं लोकत्रयान्तरम् निर्घातनिस्वनो गोरोजितवानवनिहिपते शुम्भमुक्ताञ्चरान् देवी शुम्भस्तत्प्रगिताञ्चरान् चिच्छेदस्वशरैरुग्रैः शतशोऽथ सहस्रशः ततः सा चण्डिका क्रुद्धा शूलेनाभिजगानतम् सतताभिहतो भूमो मूर्च्छितो निपपातः ततो निशुम्भः सम्प्राप्य चेतनामात्रकार्मुकः आजघानशरैर्देवीम् कालीम् केसरिणम् तथा पुनश्च कृत्वा बाहूनामयुतम् दनुजेश्वरः चक्रायुधेन दिदिजश्छादयामास चण्डिका ततो भगवती क्रुद्धा दुर्गा दुर्गार्तिनाशिनी चिच्छेदतानि चक्राणि सुशरैः सायकांश्च तान् ततो निशुम्भो वेगेन गदामादाय चण्डिका अभ्यदावद वैहन्तुम् दैत्यसेना समावृतः तस्यापतत एवाशु गदाम् चिच्छेद चण्डिका खड्गेन शितधारेण स च शूलम् समाददे शूलहस्तम् समायान्तम् निशुम्भममरार्दनम् हृदि विव्याधशूलेन वेगाविद्धेन चण्डिका भिन्नस्य तस्य शूलेन हृदया निःसृतोऽपरः महाबलो महावीर्यस्तिष्ठेति पुरुषोऽवदन् तस्य निष्क्रामतो देवी प्रगस्य स्ववनत्ततः शिरश्चिच्छेदखड्गेन ततो सावपतद्भुवि ततः सिंहश्च खादोऽग्रम् दंष्ट्राक्षुण्ण शिरोधरान् असुरांस्तांस्तथा काली शिवदूते तथा परान् कौमारी शक्तिनिर्भिन्ना केचिन्नेषुर्महासुराः ब्रह्माणि मन्त्रपूतेन तोजेनान्ये निराकृताः माहेश्वरी त्रिशूलेन भिन्नाः पेतुस्तथा परे वाराही तुण्डघातेन केचिच्चूर्णीकृता भुवि खण्डम् खण्डम् च चक्रेण वैष्णव्यादानवाकृताः वज्रेण चैन्द्रियहस्ताग्रविमुक्तेन तथा परे केचिद्विनेशुरसुराः केचिन्नष्टा महाहवात् भक्षिताश्चापरे काली शिवदूते मृगाधिपैः ॐ इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवीमाहात्म्ये निशुम्भवधो नाम नवमोऽध्यायः। अथ दशमोऽध्यायः ध्यानम्। उत्तप्त हेमरुचिराम् रविचन्द्रवह्निनेत्रा धनुःशरयुताङ्कुशपाशशूलम् रम्यैर्भुजैश्च ददधीम् शिवशक्तिरूपाम् कामेश्वरीम् हृदि भजामि दृदेन्दुलेखाम्। ॐ ऋषिरुवाच निशुम्भम् निगतम् दृष्ट्वा भ्रातरम् प्राणसम्मितम् हन्यमानम् बलम् चैव शुम्भः क्रुद्धो ब्रवीद्वचः बलावलेपाद्दुष्टे त्वम् मा दुर्गे गर्वमावह अन्यासाम् बलमाश्रित्य युध्यसे जाति मानिनि। देव्युवाच एकैवाहम् जगत्यत्र द्वितीया काममापरा
पश्यैता दुष्टमय्येव विशन्त्यो मद्विभूतयः ततः समस्तास्ता देव्यो ब्रह्माणि प्रमुखालयम् तस्या देव्यास्तनौ जग्मुरेकैवासीत्तदाम्बिका देव्युवाच अहम् विभूत्या बहुभिरिगरूपैर्यदा स्थिता तत्संहृतम् मयैकैव तिष्ठाम्याजौ स्थिरो भव ऋषिरुवाच ततः प्रववृते युद्धम् देव्या शुम्भस्य चोभयोः पश्यताम् सर्वदेवानामसुराणाम् च दारुणम् शरवर्षैश्चितैः शस्त्रैस्तथास्त्रैश्चैव दारुणैः तयोर्युद्धमभूद्भूयः सर्वलोकभयङ्करम् दिव्यान्यस्त्राणि शतशो मुमुचेयान्यथाम्बिका बभञ्जतानि दैत्येन्द्रस्तत्प्रतिघातकर्तृभिः मुक्तानि तेन चास्त्राणि दिव्यानि परमेश्वरी बभञ्जलीलयैवोग्रहुङ्कारोच्चारणादिभिः ततः शरशतैर्देवीमाच्छादयतसोऽसुरः सापि तत्कुपिता देवी धनुश्चिच्छेदचेषुभिः छिन्ने धनुषि दैत्येन्द्रस्तथा शक्तिमथा ददे चिच्छेद देवी चक्रेण तामप्यस्य करे स्थिता ततः खड्गमुपादाय शतचन्द्रम् च भानुमत् अभ्यदावत्तदा देवीम् दैत्यानामधिपेश्वरः तस्यापतत एवाशु खड्गम् चिच्छेद चण्डिका धनुर्मुक्तैश्चितैर्बाणैश्चर्म चार्ककरामलम् हताश्वः स तदा दैत्यश्चिन्नधन्वा विसारथिः जग्राहमुद्गरम् घोरम् अम्बिका निधनोद्यतः चिच्छेदापततस्तस्य मुद्गरम् निशितैः शरैः तथापि सोऽभ्यतावत्ता मुष्टिमुद्यम्य वेगवान् समुष्टिम् पातयामास हृदये दैत्यपुङ्गवः देव्यास्तम् चापि सा देवी तलेनोरस्य ताडयत् तलप्रहाराभिहतो निपपातमहीतले स दैत्यराजः सहसा पुनरेव तथोत्थितः उत्पत्य च प्रगृह्योच्चैर्देवीम् गगनमास्थितः तत्रापि सा निराधारा युयुधे तेन चण्डिका नियुद्धम् खेतदा दैत्यश्चण्डिका च परस्परम् चक्रतुः प्रथमम् सिद्धमुनिविस्मयकारकम् ततो नियुद्धम् सुचिरम् कृत्वा तेनाम्बिका सह उत्पात्य भ्रामयामास चिक्षेपधरणीतले सक्षिप्तो धरणीम् प्राप्य मुष्टिमुद्यम्य वेगितः अभ्यदावत दुष्टात्मा चण्डिका निधनेच्छया तमायान्तम् ततो देवी सर्वदैत्यजनेश्वरम् जगत्याम् पातयामास भित्त्वा शूलेन वक्षसि स गदा सुप्पपातोर्व्याम् देवी शूलाग्रवीक्षतः चालयन् सकलाम् पृथ्वीम् साध्विद्वीपाम् सपर्वताम् ततः प्रसन्नमखिलम् हते तस्मिन् दुरात्मनि जगत्स्वास्थ्यमतीवाप निर्मलम् चाभवन्नभः उत्पातमेघाः सोल्काये प्रागा संस्ते शमम् ययुः सरितो मार्गवाहिन्यस्तथा संस्तत्र पातिते ततो देवगणाः सर्वे हर्षनिर्भरमानसाः बभूवर्निहते तस्मिन् गन्धर्वाललितम् जगुः अवादयंस्तथैवान्ये नृदश्चाप्सरोगणाः बहुः पुण्यास्तथा वाताः सुप्रभो भूद्दिवाकरः
जज्ज्वलुश्चाग्नयः शान्ता शान्ता दिग्जनितस्वनाः ॐ इति श्रीमार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये शुम्भवधो नाम दशमोऽध्यायः। अथ एकादशोऽध्यायः ध्यानम्। बालरविद्युतिमिन्दुकिरीटाम् तुङ्गकुचाम् नयनत्रययुक्ताम् स्मेरमुखीम् वरदाङ्कुशपाशाभीतिकराम् प्रभजे भुवनेशीम्। ओ ऋषिरुवाच देव्याः ते तत्र महासुरेन्द्रे सेन्द्रासुरावह्निपुरोगमास्ताम् कात्याजनीम् तुष्टुवुरिष्टलाभात् विकाशिवक्त्राब्ज विकाशिताशाः। देवि प्रपन्नार्ति हरे प्रसीद प्रसीद मातर्जगतोऽखिलस्य प्रसीद विश्वेश्वरि पाहि विश्वम् त्वमीश्वरी देवि चराचरस्य। आधारभूता जगतस्त्वमेका महीस्वरूपेण यतस्थितासि अपां स्वरूपस्थितया त्वयैतत् आप्यायते कृष्णमलङ्घवीर्ये। त्वं वैष्णवी शक्तिरनन्तवीर्या विश्वस्य बीजं परमासि माया सम्मोहितं देवि समस्तमेतत् त्वं वै प्रसन्ना भुवि मुक्तिहेतुः। विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्बयैतत् का ते स्तुतिस्तव्यपरा परोक्तिः। सर्वभूता यदा देवी स्वर्गमुक्तिप्रदायिनी त्वं स्तुता स्तुत एका वा भवन्तु परमोक्तयः। सर्वस्य बुद्धिरूपेण जनस्य हृदि संस्थिते स्वर्गापवर्गदे देवी नारायणि नमोऽस्तु ते। कलाकाष्ठादिरूपेण परिणामप्रदायिनी विश्वस्योपरतौ शक्ते नारायणि नमोऽस्तु ते। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तु ते। सृष्टिस्थितिविनाशानां शक्तिभूते सनातनी गुणाश्रये गुणमये नारायणि नमोऽस्तु ते। शरणागतदीनार्त परित्राणपरायणे सर्वस्यार्ति हरे देवि नारायणि नमोऽस्तु ते। हंसयुक्तविमानस्थे ब्रह्माणि रूपधारिणी कौशाम्बहक्षरिके देवि नारायणि नमोऽस्तु ते। त्रिशूलचन्द्रागिधरे महावृषभवागिनी माहेश्वरी स्वरूपेण नारायणि नमोऽस्तु ते। मयूरकुक्कुटवृते महाशक्तिधरे नघे कौमारीरूपसंस्थाने नारायणि नमोऽस्तु ते। शङ्खचक्रगदाशार्ङ्गगृहीतपरमायुधे प्रसीतवैष्णवीरूपे नारायणि नमोऽस्तु ते। गृहीतोऽग्रमहाचक्रे दंष्ट्रोद्धृतवसुन्धरे वराहरूपिणि शिवे नारायणि नमोऽस्तु ते। नृसिंहरूपेणोऽग्रेण हन्तुम् दैत्यान् कृतोद्यमे त्रैलोक्यत्राणसहिते नारायणि नमोऽस्तु ते। किरीटिनि महावज्रे सहस्रनयनोज्ज्वले वृत्रप्राणहरे चैन्द्रे नारायणि नमोऽस्तु ते। शिवदूतेस्वरूपेण हतदैत्यमहाबले घोररूपे महारावे नारायणि नमोऽस्तु ते।
दंष्ट्राकरालवदने शिरोमाला विभूषणे चामुण्डे मुण्डमथने नारायणि नमोऽस्तुते लक्ष्मीलज्जे महाविद्ये श्रद्धे पुष्टिस्वधे ध्रुवे महारात्रिर्महाविद्ये नारायणि नमोऽस्तुते मेधे सरस्वतिवरे भूतिभाब्रवीतामसि नियते त्वं प्रसीदेशे नारायणि नमोऽस्तुते सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते भयेभ्यस्त्रागिनो देवि दुर्गे देवि नमोऽस्तुते एतत्ते वदनं सौम्यं लोचनत्रयभूषितं पातु नः सर्वभीतिभ्यः कात्यायनि नमोऽस्तुते ज्वालाकरालमत्युग्रमशेषासुरसूदनम् त्रिशूलं पातु नोर्भीतेर्भद्रकालि नमोऽस्तुते हिनस्थितैत्यतेजांसि स्वनेनापूर्यया जगत् सा गण्डा पातु नो देवी पापेभ्यो नः सुतानिव असुरासृग्वसा पङ्कचच्छितस्ते करोज्ज्वलः शुभाय खड्गो भवतो चण्डिके त्वां नता वयम् रोगानशेषानपहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणाम् त्वामाश्रिता ह्याश्रयतां प्रयान्ति एतत्कृतं यत्कदनं त्वयाद्य धर्मद्विषां देवि महासुराणां रूपैरनेकैर्बहुधात्ममूर्तिं कृत्वाम्बिके तत्प्रकरोति कान्या विद्यासु शास्त्रेषु विवेकदीपेष्वाद्येषु वाक्येषु च का त्वदन्या मम त्वगर्देति महान्धकारे विभ्रामयत्येतदतीव विश्वम् रक्षांसि यत्रोग्रविशाश्च नागा यत्रारयोदस्यु बलानि यत्र दावानलो यत्र तथाब्धिमध्ये तत्र स्थिता त्वं परिपासि विश्वम् विश्वेश्वरि त्वं परिपासि विश्वम् विश्वात्मिका धारयसीति विश्वम् विश्वेश वन्द्या भवति भवन्ति विश्वाश्रयाये त्वयि भक्तिनम्राः देवि प्रसीद परिपालय नोरिभीतेः नित्यं यथासुरवदा दधुनैव सद्यः पापाणि सर्वजगतां प्रशमं नयाशु उत्पातपाकजनितांश्च महोपसर्गान् प्रणतानां प्रसीद त्वं देवि विश्वार्तिहारिणी त्रैलोक्यवासिनामेद्ये लोकानां वरदा भव देव्युवाच वरदागं सुरगणा वरं यन्मनसेच्छत तं वृणध्वं प्रयच्छामि जगतामुपकारकम् देवावूचुः सर्वा बाधा प्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव त्वया कार्यमस्मद्वैरिविनाशनम् देव्युवाच वैवस्वतेऽन्तरे प्राप्ते अष्टाविंशतिमे युगे शुम्भ निशुम्भश्चैवान्या उत्पत्स्येते महासुरौ नन्दगोपगृहे जाता यशोदा गर्भसम्भवा ततस्तौ नाशयिष्यामि विन्ध्याचलनिवासिनी पुनरप्यतिरौद्रेण रूपेण पृथिवीतले अवतीर्यहनिष्यामि वैप्रचित्तां सुदानवान् भक्षयन्त्याश्च तानुग्रान् वैप्रचित्तान् महासुरान् रक्तादन्ता भविष्यन्ति दाडिमे कुसुमोपमाः ततो मां देवताः स्वर्गे मर्त्यलोके च मानवाः स्तुवन्तो व्याहरिष्यन्ति सततं रक्तदन्तिका भूयश्च शतवार्षिक्या मनावृष्ट्या मनम्भसि मुनिभिः संस्तुत भूमो सम्भविष्याम्ययोनिज ततः शतेन नेत्राणां निरीक्षिष्यामि यन्मुनीन् कीर्तयिष्यन्ति मनुजाः शताक्षीमिति मां ततः
ततोऽहमखिलम् लोकमात्मदेहसमुद्भवैः भरिष्यामि सुराशाकैरावृष्टेः प्राणधारकैः शाकम्भरीति विख्यातिम् तदा यास्याम्यहम् भुवि तत्रैव च वदिष्यामि दुर्गमाख्यम् महासुरम् दुर्गादेवीति विख्यातम् तन्मे नाम भविष्यति पुनश्चाहम् यदा भीमम् रूपम् कृत्वा हिमाचले रक्षांसि भक्षयिष्यामि मुनीनाम् त्राणकारणात् तदा माम् मुनयः सर्वे स्तोष्यन्त्यानम्रमूर्तयः भीमादेवीति विख्यातम् तन्मे नाम भविष्यति यदा रुणाख्यस्त्रैलोक्ये महाबाधाम् करिष्यति तदाहम् ब्राह्मरम् रूपम् कृत्वा सङ्ख्याय षट्पदम् त्रैलोक्यस्य गिदार्थाय वदिष्यामि महासुरम् ब्राह्मरीति च माम् लोकास्तदा स्तोष्यन्ति सर्वतः इत्थम् यदा यदा बाधा दानवोत्सा भविष्यति तदा तदावतीर्याहम् करिष्याम्यरि संक्षयम् ॐ इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवीमाहात्म्ये देव्या स्तुतिर्नाम एकादशोऽध्यायः।